अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः, अनुष्टुप् छन्दः, श्रीनारायणो देवता, श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डाख्याश्चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रा वसुन्धरा शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारी पापहारी नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोपादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना अग्निदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकाय सम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देव चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मचक्रं स्वदृश्यते सौभाग्यं सन्ततिं दत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदौ तत्र देश्येत वाराहं वामनं तथा गोपदौ तत्र दृश्येत। वाराहं वामनं तथा। पीतवर्णस्तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम्। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामदेवस्य लक्षणम्। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण सङ्कीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलग्रे तुरणं ध्रुवम्। ललाटे शेषभोगस्तु शिरोरुपरि काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम्। वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्भोष्टे च दरिद्रं स्यात्पिङ्गले हानिरेव च लग्नचक्रे भवद्वाधिपदारे मरणं ध्रुवम्। पादोदकञ्च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितम्। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः। तस्मात् सम्पूजयेत् ध्यात्वा पूजितं चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः। स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथग्वर्णस्तु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्याना अगम्यागम्य कोटयः ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः अनुष्टुप् छन्दः श्रीनारायणो देवता श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डाख्याश्चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रा वसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारी पापहारी नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोपादोदकं पीत्वा शिरसा धारायाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना अग्निदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाकायसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देव चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मचक्रं स्वदृश्यते सौभाग्यं सन्ततिं दत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदौ तत्र देश्येत वाराहं वामनं तथा गोपदौ तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णस्तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम्। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामदेवस्य लक्षणम्। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण सङ्कीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलग्रे तुरणं ध्रुवम्। ललाटे शेषभोगस्तु शिरोरुपरि काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम्। वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गळम्। लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्भोष्टे च दरिद्रं स्यात्पिङ्गळे हानिरेव च। लग्नचक्रे भवद्वाधिपदारे मरणं ध्रुवम्। पादोदकञ्च निर्माल्यं मस्तके धारयेत् सदा। विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितम्। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। शालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। शालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः। तस्मात् सम्पूजयेद्ध्यात्वा पूजितं चापि सर्वदा। शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः। स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथग्वर्णस्तु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्याना अगम्यागम्यकोटयः। ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। अस्य श्रीशालग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः, अनुष्टुप् छन्दः, श्रीनारायणो देवता। श्रीशालग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिरवाच। श्रीदेवदेवदेवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच। गण्डाख्याश्चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रा वसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला। उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति। शालग्रामशिलावारी पापहारी नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोपादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षाल्य शुद्धं तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति। विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः यो स्नाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यं प्राप्नोति यज्ञायुतकोटिपुण्यं। खण्डिताः स्फुटिता भिन्ना अग्निदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्कायसम्भवं शीघ्रं नश्यति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देव चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मचक्रं स्वदृश्यते सौभाग्यं सन्ततिं दत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदौ तत्र देश्येत वाराहं वामनं तथा गोपदौ तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णस्तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितम्। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानां वामदेवस्य लक्षणम्। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितं पूर्णद्वारेण सङ्कीर्णा पीतरेखा च दृश्यते। चक्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिपिटे च महादुःखं शूलग्रे तुरणं ध्रुवम्। ललाटे शेषभोगस्तु शिरोरुपरि काञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणम्। वामपार्श्वे च वैचक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथग्वर्णस्तु दृश्यते। लम्भोष्टे च दरिद्रं स्यात्पिङ्गले हानिरेव च लग्नचक्रे भवद्वाधिपदारे मरणं ध्रुवम्। पादोदकञ्च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितम्। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामशिलाबिन्दुर्हत्या कोटिविनाशनः। तस्मात् सम्पूजयेत् ध्यात्वा पूजितं चापि सर्वदा। शालग्रामशिलास्तोत्रं यः पठेच्च द्विजोत्तमः। स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथग्वर्णस्तु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्याना अगम्यागम्यकोटयः। ताः सर्वा नाशमायान्ति विष्णोर्नैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्माघनाशनं। तस्मादष्टगुणं पापं भूमौ बिन्दुनिपातनात्। इति श्रीभविष्योत्तरपुराणे गण्डकीशिलामाहात्म्ये श्रीकृष्णयुधिष्ठिरसंवादे शालग्रामस्तोत्रं सम्पूर्णम्।